नवग्रहध्यानस्तोत्रम् प्रत्यक्षदेवं विशदं सहस्रमरीचिभिः शोभितभूमिदेशं सप्ताश्वगं सद्वजहस्तमाद्यं देवं वजेहं मिह्रं ह्यदब्जे शङ्कप्रभमेन प्रियं शशाङ्कमीशानमौलिस्थितमीडव्यवृत्तं तमीपतिं नीरजयुग्महस्तं ध्याये ह्यदब्जे शशिनं ग्रहेशम् प्रतप्तगाङ्गेयनिबंह ग्रहेशं सिंहासनस्तं कमलासिहस्तं सुरासुरैः पूजितपादपद्मं भौमं दयालुं हृदये स्मरामि सोमात्मजं हंसगतं विबाहुं शङ्खेन्दुरूपं हसिपाशहस्तं दयानिधिं भूषणभूषिताङ्गं बुधं स्मरे मानसपङ्कजेहं तेजोमयं शक्तित्रिशूलहस्तं सुरेन्द्रज्येष्ठैः स्तुतपादपद्मं मे दा निधिं गतं द्विबाहुं गुं स्मरे मानसपङ्कजेऽहं ननिभं द्विभुजं दयालुं पीताम्बुरं द्रुतसरोरुहद्वन्दशूलं क्रौञ्चासनं सुसुरसेवितपादपद्मं शुक्रं स्मरे द्विनयं यदि पङ्कजेऽहं नीलाञ्जनाभं मिहिरेष्टपुत्रं ग्रहेश्वरं पाशभुजङ्गपानीं सुरासुराणां भयदिं द्विबाहुं शनिं स्मरे मानसपङ्कजेहं सीतां सुमित्रान्तकमीड्यरूपं घोरं च वैडूर्यनिबं विबाहुं त्रैलोक्यरक्षाप्रदमिष्टदं चराहुं ग्रहेन्द्रं हृदये स्मरामि लाङ्गुल्ययुक्तं भयदं जनानां कृष्णाम्बुभृत्सन्निभमेकवीरं कृष्णाम्बरं शक्तित्रिशूलहस्तं केतु बजे मानस पंकजे हम